వెంకటేశ్వర భక్తి ఛానల్ ద్వారా వీక్షిస్తున్నటువంటి భక్త జన సముద్రమునకు శ్రీ పద్మావతి అమ్మవారి యొక్క ఆశీస్సులు. కళ్యాణోత్సవం జరుగుతున్నంతసేపు ఒకరితో ఒకరు మాట్లాడుకోకుండా అర్చకులు చేసేటువంటి విధి విధానాలను చూస్తూ భగవంతు అమ్మవారి స్వామివారి యొక్క అనుగ్రహానికి పాత్రులు కండి. మేము సంకల్పం చెప్తాము. మేము సంకల్పం చెప్పినప్పుడు మీరు కూడా మనస్సులోనే సంకల్పం చెప్పుకుంటూ మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి వారి యొక్క గోత్రనామములు కూడా మనస్సులోనే స్మరించుకుంటూ అమ్మవారిని ధ్యానించండి. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. యశ్వత్తరవక్తాక్ష పారిసజ్జా పరిషితం విఘ్నం నిఘ్నం చ దదతం విశ్వక్షీణం సమాక్షయే. గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయ ప్రాప్తి శ్వేతవరహాః కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భరతవర్షే భరతఖండే మేరోః అశ్విన్నమర్తమానే వ్యవహారికే చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణాం మధ్యే శ్రీ విశ్వావసునామ సంవత్సరే దక్షిణాయనే వర్ష ఋతు శ్రావణమాసే కృష్ణపక్షే అష్టమ్యాయాం వాసరః వాసరస్థు స్థిరవాసరస్థాయాం శుభనక్షత్ర కృత్తికా నక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం శ్యాం శుభతిథౌ శ్రీ భగవదాజ్ఞాయాం భగవత్కైంకర్యరూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీ భోగ శ్రీనివాసమేత శ్రీ పద్మావతి దివ్య శ్రీ ప్రణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం క్షేమశ్రేరవీరవిజాహిరారోగ్య అష్ట ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థకామమోక్ష చతుర్విల బలపురుషార్థసిద్ధ్యర్థం ఇష్టకామ్యార్థసిద్ధ్యర్థం మనోవాంఛదా ఫలపూర్ణఫలసిద్ధ్యర్థం రాజద్వారీ సర్వకార్యానుకూల సిద్ధ్యర్థం శ్రీ పద్మావతి పరిపూర్ణకటాక్ష సిద్ధ్యర్థం శ్రీ పద్మావతి దివ్య శ్రీ చరణారవిందయోః ప్రాతఃకాల కళ్యాణోత్సవాంగ ఆచార్యముఖేన కారయిష్యే ఇతి సంకల్ప్యాం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో పద్మసుందర్యై నమో నమః. శుభోదయం. శుభాన్ని అందించేటువంటి చక్కని శ్రీ విశ్వావసునామ సంవత్సరం, దక్షిణాయనం, వర్ష ఋతువు, శ్రావణమాసం, కృష్ణపక్షంలో చక్కగా అష్టమి తిథిపూర్వకంగా సాగుతూ ఉండేటువంటి కృష్ణాష్టమి వ్రతదినంగా చెప్పబడే శ్రేష్టమైనటువంటి ఆ భగవానుని యొక్క దివ్య అవతార జన్మతిథి అయినటువంటి ఈ కృష్ణ జన్మాష్టమి శుభకాలంలో అదిగో స్వయంగా భగవానుడు అద్భుతమైన రీతితో తాము స్వయంగా ఇక్కడ ఆవిర్భవింపజేసినటువంటి దివ్య మంత్రమూర్తి మాతృమూర్తి శ్రీమతి పద్మావతి దివ్య మాతృమూర్తి తమ యొక్క శ్రేష్టమైనటువంటి తిరుచుకనూరు మంత్రక్షేత్రం నుంచి తమ నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని ఈ శుభదినం నాడు నిర్వహించుకుంటూ వస్తున్నటువంటి శుభంకరమైనటువంటి క్షణాలు. అద్భుతమైనటువంటి రీతితో మాతృమూర్తి అదిగో చక్కగా ఆచార్యులు కైంకర్యపరుల యొక్క శ్రేష్టమైనటువంటి భక్తి శ్రద్ధాపూర్వకమైనటువంటి విశేషాలతో భక్త సంకల్పపూర్వకంగా వారు చక్కగా ఆ కళ్యాణోత్సవ విశేషాన్ని జయాసూత్రవతి సమేతంగా ఇక్కడ ఆరంభిస్తున్నటువంటి శుభక్షణాలు. అంగం హరే పులకభూషణమాశ్రయంతి భృంగాంగనేవ ముకుళాభరణం తమాలం అంగీకృతాఖిల విభూతిరపాంగలీలా మాంగళ్యదాస్తు మమ మంగళదేవతాయాః. మంగళదేవతగా సుప్రసిద్ధమైనటువంటి మాతృమూర్తి ఏ శ్రేష్టమైనటువంటి తిరుచుకనూరు అందమైనటువంటి పద్మ సరోవరంలో ఆవిర్భవించారు, అటువంటి ఆ దివ్య స్థానం నుంచి అదిగో సమస్త భక్తజన సముద్రాన్ని కూడా ఆశీర్వదిస్తూ చక్కగా కళ్యాణోత్సవ విశేషాన్ని సాంగంగా వేదమంత్రయుతంగా నిర్వహిస్తూ ఉన్నారు. ఇందిరారమణ గోవింద. పవిత్రేణ పునాహిమా శుక్రేణ దేవదీద్యతే అగ్నే క్రత్వా క్రతో గుమ్రను యత్తే పవిత్రమర్చిషీం అగ్నే విదదమంతరా బ్రహ్మదేన పునీమహే భాభ్యాం దేవ సవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవీ పునతి దేవ్యాగాత్ యస్య భక్వే సనవో వేదపృష్ఠాః తయా మదంతః సధమాద్యేషు వయగ్రస్యామపతయోరయీణాం వైశ్వానరో రశ్మిభిర్మా పునాదో పాదప్రాణేనే శిరోమయో భూః या वा पृथिवी पयसापयोभिः पुनीतां बृहद्भिः सविदस्रभिः वरिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यं कृतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यपावमाने रद्धेति श्रीभिः सम्भृतकं रसं सर्वकं सबोधमश्नाति सदितमातरिस्वना पावमानीर्यो अध्येति श्रीभिः सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमानी स्वस्ययनीः सुदुघाहि पयस्वतीः श्रीभिः सम्भृतो रसः ब्राह्मणे सुमृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमथ अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्ययनीः सुदुघाहि घृतस्तुतः श्रीभिः सम्भृतो रसः ब्राह्मणे सुमृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा राजापत्यं पवित्रं सदोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं ओदं ब्रह्म पुनीमहे इन्द्रस्य नीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामूर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। Oh! भगवान् वृषभायमतीनाम् योगात्रभिद्वज्रभृद्यो हरिष्ठाः सैन्द्रचित्रागम् अभितृन्धिवाजान् आते सुष्मा वृषभयेत् पश्चात् उत्तरादधरागा पुरस्तात् आविश्वतोऽभिसमेत्वर्वा इन्द्रद्युम्नकंसुवर्वद्धेऽस्मे प्राश्वस्मै पुरोरथम् इन्द्राय शोषमर्चता अभीके चतुलोककृत् सङ्गे समत्सुरत्रः अस्माकं बोधिचोदिता अभन्तामन्यकेषा जागा अधिधन्वसु इन्द्रं वयगं सुनासीरम् अस्मिन् यज्ञे हवामहे आवाजैरुपनोगमत् इन्द्राय सुनासीराय सुजाजुहुतनो हविः सुषदां प्रतिमेदरः प्रहव्यानि घृतवञ्चस्मै हर्यस्वाय भरता धृजोषाः इन्द्रत्वभिर्ब्रह्मणा प्रसादः सुनासीरे हविरिदञ्जुषस्व वयसुपर्णा उपसेतुरिन्द्रम् प्रियमेधाविषजो नाथमानाः अपध्वान्तमोर्निः बोद्धिचक्ष मोक्षस्वान्निधयेव बद्धान् इन्द्राय गायत मरुतो वृत्रहन्तमम् येन ज्योतिरजनयन् ऋतावृतः देवं देवाय जागृवि कामिहैकाः कैमे पतङ्गाः पाञ्चालाः वदन्ति अनावृतैनान् सुसमन्तु देवाः सौपर्णं चक्षुस्तनुवा विधेय देवावन्दस्ववरुणं बृहन्तम् नमस्याधीरममृतस्य गोपाम् स नः शर्म त्रिविरोधं वियगंसते योऽयं पादप्रत्यभिः सदा नः नाके सुपर्णमुपयत्पतन्तम् कृतावेनन्ताभ्यचक्षतत्वा हिरण्यपक्षं वरुणस्य दूतम् यमस्य योनौ सगुणं भुरण्यं सन्नो देवीरभिष्टये आपो भवन्तु पीतये संयारभिस्रवन्तु नः ईशानावार्याणां क्षयन्ते शर्षणीनाम् अपो याचामि भेषजम् अप्सु मे सोमो अब्रवीत् अन्तर्विश्वानि भेषजाम् अग्निं च विश्वसम्भुवम् आपश्च विश्वभेषजीः यदप्सु ते सरस्वती गोष्वस्वेषु यन्मधु तेन मे वाजिनीवती मुखमङ्घि सरस्वती या सरस्वती वै सम्भल्या तस्यां मे रास्व तस्यास्ते भक्षीया तस्यास्ते भूयिष्ठभाजो भूयास्म आन्वदस्मि मदसि त्वमेतत् ममासि योनिस्तव योनिरस्मि ममैव सन्वह हव्यान्यग्ने पुत्रः पित्रे लोककृज्जातवेदः इहैव सन्तत्र सन्तन्त्वाग्ने प्राणेन वाचा मनसा बिभर्मि शिरो मा सन्तमायुर्मा प्रहासीत् ज्योतिषा त्वा वैश्वानरेणोपतिष्ठे अयं ते योनिरृत्वियः यतो जातो अरोचथाः सञ्जानन्नग्र आरोह अधानो वर्धया रयिं या ते अग्ने यज्ञियातनोस्तयेह्यारोह आत्मानम् अच्छावसूनि कृण्वन्नस्मे नर्या पुरूणि यज्ञो भूत्वा यज्ञमासीदस्वां योनिं जातवेदो भुव आजायमानः सक्षयैः उपावरोह जातवेदः पुनस्त्वां देवेभ्यो हव्यं वहतु प्रजानन् आयुः प्रजागं रयिमस्मासु धेहि अजस्रो दीदिहि नो दुरोणे तमिन्द्रं जाहवेमि मघवानमुग्रं सत्रादधानमप्रतिष्ठुतं सवागंसि मगमहिष्ठो गीद्भिराजयज्ञियो भवर्तते रायेणो विश्वासुपथा कृणोतु वज्री त्रिगदृगेषु महिषो यवाचिरन्तु विशुष्मास्त्रिपदे सोममविवद्विष्णुना धृतं यथा वसते स एं ममादमहि कर्म कर्तवे महामुरम्। सैनगं सस्यदेवं देवः सत्यमिन्दुगं सत्य इन्द्रः विदच्यति शरमारुक्तवद्रेः मयि बाधः पूर्यगं सत्रियः अग्रन्नयत् सुमत्यक्षराणाम् अच्छारवं प्रथमाजानतीगात् इदज्यव्यगं शरमा दृढमूर्ध्वम् येनानुगं मानुषी भोजते विटे आये विश्वास्वपत्यानि चक्रुः अन्नानासमृतत्वाय गातुं त्वन्नृभिर्नृपते देवहूतौ भूरीणि विश्वाहर्यस्वहगुंसि तन्निदस्युञ्चमुनिं नुनिञ्चास्वावयोदभीतये सुहन्तु एवावाहि प्रत्नसानन्दतु त्वां ब्रह्मवावरस्वतगीर्भिः आविश्वोर्यं कृणुहि विभिः दहि शत्रोगौरभिगा इन्द्रतृन्धि अग्ने बाधस्व विमरुधोऽनुदस्व अपामिवा अपरक्षागंसिसेधा अस्मात् समुद्रात् बृहतो दिवो नः अपां भूमानमुपनसृजेह यज्ञप्रतिष्ठतु मतो सुसेवा आत्वा असोनि पुरुषा विसन्तो दीर्घमायुर्यजमानाय कृण्वन् अथामृतेन चरितारमङ्घि इन्द्रसुनावद्वितनोति श्रीराम् संवत्सरस्य प्रतिमानमेतत् अर्कस्य ज्योतिस्तदिदा सज्ज्येष्ठम् संवत्सरगं सुनवत्सीरमेतत् इन्द्रस्य राधप्रयतं पुरुत्मना तदर्करूपं विमिमानमेति द्वादशारे प्रतितिष्ठते दृशा अश्वायन्तो गव्यन्तो वाजयन्तः अवामहे त्वोपगन्तव आभूषन्तस्त्वा सुमतौ नवाया वयमिन्द्रत्वा सुनगं हुवेम। स्वाद्वित्वा स्वादुना तीव्रां तीव्रेण अमृतामृतेन मधुमतीं मधुमतां सजामि सगं सोमेन सोमास्यस्विभ्यां वच्यस्व सरस्वत्यै वच्यस्व इन्द्राय सुत्राम्णे वच्यस्व हरितोषिञ्जता सुतं सोमो यवोत्तमगं हविः धन्वायो नर्यो अप्सन्तरा ममद्रिभिः पुनातु ते परिश्रुतं सोमगं सूर्यस्य दुहिता वारेण शश्वदातना वायुभूतपवित्रेण प्राण सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा वायुभूतपवित्रेण प्रत्यङ् सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा ब्रह्मक्षत्रं भवते तेज इन्द्रियां सुरया सोमः सुतासुतो मदाय शुक्रेण देवदेवता पिपृग्धि तसेनान्नं यजमानाय सुविरङ्गयवमन्तो यवञ्चित् यथा दान्त्यनुपूर्वं वियोजा हेषां कृणुत भोजनानि ते बर्हिषो नमावृत्तिन्न जग्मः त्वयामगृहीतस्य श्रीभ्यां त्वाजुष्टं गृह्णामि सरस्वत्या इन्द्राय सुत्राम्णे तेजो निस्तेजसे त्वा वीर्याय त्वा बलाय त्वा तेजोऽसि तेजो मयि धेहि वीर्यमसि वीर्यं मयि धेहि बलमसि बलं मयि धेहि नानाहिवान् देवहितकं सदकृतं मासकं सृक्षासां परमे व्योमन् सुरात्वमधिसुष्मिणे सोम एषः मामाहिगंसे स्वां योनिमाविशन् त्वयामगृहीतस्याश्विनं तेजः सारस्वतं वीर्यम् ऐन्द्रं बलम् एषो निर्मोदाय त्वा आनन्दाय त्वा महसे त्वा अजस्य मयि धेहि। मन्युरसि मन्युं मयि धेहि महासि महा मयि धेहि सहसि सह मयि धेहि। यां व्याघ्रं विशोचिका उभौरकं च रक्षति सेनं वदत्रिणगं सिंहां सेमं पात्वगंहसः। विव्रजः सविमा वाक्मना वृन्दा सोमो राजा वृतगं सुतः ईशेनाजहान्मृत्यं हृदेन सत्यमिन्द्रियं विपानगं शुक्रमन्धसः इन्द्रस्येन्द्रियम् इदं वयोमृतं मधो सोममभ्यव्यपिबत्। हृदेन सत्यमिन्द्रियम् अद्भ्यः क्षीरं व्यपिबत् कृङ्गाङ्गिरसो धियाम् हृदेन सत्यमिन्द्रियम् अन्नात् परिसृतो रसम् ब्रह्मणा व्यपिबक्षत्रम् तेन सत्यमिन्द्रियम् हेतोमूत्रं विजहाति योनिं प्रविशदिन्द्रियं गर्भो जरायुनावृतः कुल्पञ्जहाति जन्मना हृदेन सत्यमिन्द्रियं वेदेन रूपे व्यकरोत् सदा सती प्रजापतिः सोमेन सोमो सोमोऽप्यपिबत् सदा प्रजापतिः हृदेन सत्यमिन्द्रियं दृष्ट्वा रूपे व्याकरोत् सत्यानृते प्रजापतिः अश्रद्धामनुते दधात् हृदेन सत्ये प्रजापतिः हृदेन सत्यमिन्द्रियं दृष्ट्वा परिसृतो रसं शुक्रेण शुक्रं व्यपिबत् अयः सोमं प्रजापतिः हृदेन सत्यमिन्द्रियं पिपानकं शुक्रमन्धसः इन्द्रस्येन्द्रियम् इदं वयोमृतं मधु सुरावन्तं बर्हिषदगं सुवीरं यज्ञगं हिन्वन्ति महिषा नमोभिः दधानाः सोमं दिवि देवतासु मदेमेन्द्रं यजमानाः स्वर्गाः यस्ते रसः सम्भृत ओषधीषु सोमस्य सुष्मः सुरया सुतस्य तेन जिन्व यजमानं मदेन सरस्वतीमश्विनामिन्द्रमग्निं यमश्विना नमुचेरासुरादधि सरस्वत्यसनोदिन्द्रियाय हिमन्तकं शुक्रं मधुमन्तमिन्दुं सोमकं राजानमिह भक्षयामि। यदत्र रिक्तकं रसिनः सुतस्य यदिन्द्रो अपि वच्छचीभिः अहं तदस्य मनसा शिवेन सोमकं राजानमिह भक्षयामि। पितृभ्यः स्वधाविभ्यः स्वधा नमः। पितामहेभ्यः स्वधाविभ्यः स्वधा नमः। कपितामहेभ्यः स्वधाविभ्यः स्वधा नमः। अक्षन् पितरः अमीमदन्त पितरः अतिद्रवन्त पितरः अमीमृजन्त पितरः पितरः शुन्धध्वं पुनन्तु मा पितरः सोम्यासः पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण सदायुषा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण सदायुषा विश्वमायुर्व्यश्नवै अग्न आयोगं शिपवसेऽग्ने पवस्व पवमानस्व वर्जनः पुनन्तु मा देवजनाः जातवेदः पवित्रपद्यत्ते पवित्रमर्चिषि उभाभ्यां देवसवितर्वैश्वदेवी पुनति ये समानाः समनसः पितरो यमराज्ये तेषां लोकस्वधा नमः। यज्ञो देवेषु कल्पतां ये स जाताः समनसः जीवा जीवेषु मामगाः तेषां कल्पताम्। अस्मिन् लोके शतकं समाः त्वे श्रुति अशृण्वन् पितॄणाम् अहं देवानामुतमर्त्यानां याभ्यामिदं विश्वमेजत्समेति यदन्तरा पितरं मातरं च इदगं हविप्रजननं मे अस्तु दशवीरगं सर्वगणज्ञस्वस्यये आत्मसनि प्रजासनि। अससन्यभयसनि लोकसनि अग्निप्रजां बहुलां मे करोतु। अन्नं वयोरेतो अस्मासु धत्ता आयस्पोषमिषमूर्जमस्मासु दीधरत् स्वाहा। ఓం నమో పద్మహస్తాయై నమో నమః. రత్నగర్భస్థితే లక్ష్మీః పరిపూర్ణహిరణ్మయే సమాగచ్చ సమాగచ్చ స్థిత్వాశు పురతో మమ. ఎంతో భక్తిభావంతో శ్రద్ధాయుతమైనటువంటి శ్రేష్టమైనటువంటి భావ విశేషంతో ఆచార్యులు కైంకర్యపరులు పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి సమస్తమైనటువంటి కళ్యాణ కార్యాలను నిర్వహిస్తూ ఉన్నారు. అంగరంగ వైభోగంగా అద్భుతమైన అలంకారాలతో సన్నద్ధమైనటువంటి పెండ్లి కుమార్తెగా నవవధువుగా శ్రీమతి పద్మావతి అమ్మవారు అదిగో సన్నద్ధమై స్వర్ణ సింహాసనం మీద ప్రకాశిస్తూ ఉండగా శ్రేష్టమైనటువంటి స్వర్ణ సింహాసనం మీద స్వామివారు నూతన వరుడుగా చక్కగా ప్రకాశవంతమైనటువంటి కన్నులతో స్ఫురద్రూపంతో చెదరని చిరునవ్వులతో స్వామి అదిగో కీర్తిముఖం ప్రకాశిస్తూ ఉండగా వధూవర పూజాత్మకమైనటువంటి లక్ష్మీనారాయణ పూజా విశేషాన్ని స్వీకరించారు. అమ్మవారు కూడా పూర్ణాసూత్రేణ గవయో వయంతి అశ్వినాయజ్ఞగంసవితా సరస్వతి ఇంద్రస్య రూపం వరుణాభిషజ్యన్ తదస్య రూపమమృతగం సచీభిః తిస్రో దధర్దేవతాः సగుణరాణాः లోమాని షష్పైర్బహుధానతోక్మభిः ప్రగస్య మాగం సమభవన్నలాజాः తదస్వినాభిషజా రుద్రవర్ధని సరస్వతీ వయసి పేశో అంతరः అస్థిమజ్జానం మాసరైः కారోదరేణ దధతో గవాన్ త్వచి సరస్వతీ మనసా పేశలం వసు నాసత్యాభ్యాం వయతి దర్శతం వపుః అసంపరిశ్రుతానరోహితం నగ్నహృదీరస్తసరన్నవేమాం వయసా శుక్రమమృతం జనిత్రం సురయామోత్రా జనయంతి రేతః అపామతిందుర్మతిం బాధమానాः ఊవధ్యం వాదగౌతభవందధారాత్ హృదయేన సత్యం రోడాసేన సవితా జజానాం యకృత్ప్రోమాణం వరుణోభిషజ్యన్ మదస్మే వాయవ్యైర్నమినాతి పిత్తం తాంత్రాణి స్థాళీ మధుపిన్వమానా ఉదాపాత్రాణి సుదుఘానధేనుః శయనస్య వత్రన్న ప్లీహాసచీభిः ఆసందీనాభిరుదరన్న మాతా కుంభోవనిష్టర్జనితా సచీభిः యస్మిన్నగ్నేయోన్యాం గర్భో అంధః ప్రాశీర్వ్యక్తశతధార ఉత్సః ేన కుంభీకస్వధాం పితృభ్యः ముఖగం సదస్య శిరయిత్సదేన జిహ్వా పవిత్రమస్మినాసగం సరస్వతి చ బాలः స్వస్తిర్నసే పోహరసాదరస్వీ అశ్వీభ్యాం చక్షురమృతంగ్రహాభ్యాం సాగేన తేజో హవిషా సుతేన పక్ష్మాణి గోధూమైక్వలైరుతాని కేశో న శుక్లమసితం వసాతే అవిర్నమేషో న శివీత్యాయ ప్రాణస్య పంథా అమృతోగ్రహాభ్యాం సరస్వత్యుపవాగైర్వ్యానం నస్యాని బర్హిర్బదరైర్జజాన ఇంద్రస్య రూపమృషభో బలాయ కర్ణాభ్యాగశ్రోత్రమమృతంగ్రహాభ్యాం యవాన బర్హిర్భువి కేసరాణి కర్కంధుజజ్ఞే మధుసారఘం ముఖాత్ ఆత్మన్నుపస్థేన మృగస్య లోమాం ముఖే శ్మశ్రూణి నవ్యాఘ్రలోమం కేశానశీర్షనేశసే శ్రియైశిఖా। सिंहस्य लोमत्विषिरिन्द्रियाणि अङ्गान्यात्मन्भिरजातदस्विना आत्मानमङ्गैः समधात् सरस्वती इन्द्रस्य रूपकं शतमानमायुः चन्द्रेण ज्योतिरमृतं दधाना सरस्वती योऽन्याङ्गर्भमदः अश्विभ्यां पत्नी सुकृतं बिभर्ति अपागुं रसेन वरुणो न साम्ना इन्द्रगस्वे जनयन्नप्सुराजा तेजःवसूनागं हविरिन्द्रियावत् परिश्रुता वयसा सारघं मधु अश्विभ्यां दुग्धं विषजा सरस्वत्या सुधा सुताभ्याम् अमृता सोम इन्दुः मित्रस्य वरुणासि समहं विश्वैर्देवैः क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि स्योनामासीद सुषदामासीद मा त्वाहि गुंसीत् मा माहि गुंसीत् निषदादधृतव्रतो वरुणः तस्यास्त्वा साम्राज्याय सुक्रतुः देवस्य त्वा सवितुः प्रसवे अश्विनार्बाहुभ्याम् ओष्णाहस्ताभ्याम् अश्विनार्भैषज्येन तेजसे ब्रह्मवर्चसायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनार्बाहुभ्याम् ओष्णोहस्ताभ्याम् सरस्वती भैषज्येन वीत्यायान्नाद्यायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनार्बाहुभ्याम् ओष्णोहस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियससे बलायाभिषिञ्चामि कोऽसि कथमोऽसि तस्मै त्वा गायत्वा श्लोका सुमङ्गला सत्यराजान् शिरो मे श्रीः यशोमुखम् विषिकेशाश्चश्मश्रूणि राजा मे प्राणोऽमृतम् सम्राट् चक्षुः विराट् श्रोत्रम् जिह्वा मे भद्रम् वाङ्महः मनोमन्यः स्वराट् भामः मोदा प्रमोदाङ्गुलीरङ्गानि चित्तं मे सह बाहु मे बलमिन्द्रियम् हस्तौ मे कर्मवीर्यम् आत्मा क्षत्रमुरो मम वृष्टेर्मे राष्ट्रमुदरमगंसौ ग्रीवाश्च श्रोण्यौ पुरो अरत्नी जानुनी विशोमेऽङ्गानि सर्वतः नाभिर्मे चित्तं विज्ञानम् वायुर्मे भजतिर्भजते आनन्दनन्दावाण्डौ मे मगः सौभाग्यं वसः जङ्घाभ्यां पद्भ्यां धर्मोऽस्मि विशिराया प्रतिष्ठितः प्रतिक्षत्रे प्रतिष्ठामि राष्ट्रे प्रत्यस्वेषु प्रतिष्ठामि घोष प्रत्यङ्गेषु प्रतिष्ठाम्यात्मन् प्रतिप्राणेषु प्रतिष्ठामि पुष्टे प्रतिद्यावा पृथिव्याः प्रतिष्ठामि यज्ञे त्वया देवा एकादश त्रयस्त्रिकंसा सुराधसः बृहस्पतिपुरोहिताः देवस्य सवितुः देवा देवैरवन्तु मा प्रथमा द्वितीयैः द्वितीयास्तृतीयैः तृतीयाः सत्येन सत्यं यज्ञेन यज्ञो यजुर्भिः यजोगं विरामभिः सामान्यर्भिः ऋचो याज्याभिः याज्यावषट्कारैः वषट्कारा आहुतिभिः आहुतया मे कामान् समर्थयन्तु। स्वाहा। लोमानि प्रयतिर्मम त्वं मानतिरागतिः मागुंसं म उपनतिः वस्वस्थि मज्जाम आनतिः यद्देवादेवहेडनं देवादश्च कृमावयम् अग्निर्मातस्मादेन सह विश्वान्मुञ्चत्वगं हसः यदिति वा यदि नक्तम् येनागंसि च कृमावयम् वायुर्मातस्मादेन सह विश्वान्मुञ्चत्वगं हसः यदि जाग्रद्यदि स्वप्ने येनागंसि च कृमावयम् सूर्यो मातस्मादेन सह विश्वान्मुञ्चत्वगं हसः यद्ग्रामे यदरण्ये यत्सभायां यदिन्द्रिये यच्छोत्रे यदर्ये येनश्च कृमावयम् यदेकस्याधिधर्मणि तस्यावयजनमसि यदापो अग्निया वरुणेति सभामहे ततो वरुणनो मुञ्च अवभृशनिजङ्गुणनि चेतुरसि निजङ्गुण अवदेवैर्देवकृतमेनो यात् अवमर्त्यैर्मर्त्यकृतम् रोराणो देवरिषस्पाहि सुमित्राण आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुः योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मः सेन्नस्नात्विमलादिव भूतं पवित्रेणेवाज्यम् आपः मैनसः उद्वयन्तमसस्परि पश्यन्तो ज्योतिरुत्तरं देवं देवत्रा सूर्यम् अगन्मज्योतिरुत्तमम् प्रतियुतो वरुणस्य वासः तेधोऽस्येधिषीमहि समिरसि तेजोऽसि तेजोमयि धेहि अपान्वचारिषं रसेन समसृक्ष्महि वयस्वागमाग्न आगमं तं मासगं सृज वर्चसा प्रजया च धनेन च समाववर्ति पृथिवी समोषाः समसूर्यः समविश्वमिदं जगते वैश्वानरज्योतिर्भूयासं विभुं कामं व्यश्नवै भूस्वाहा होतायक्षत्समिधेन्द्रमिलस्वदे आभा पृथिव्या अधि समिध्यते ओजिष्ठश्चर्षणि सहान् वेत्वाज्यस्य होतर्यजा होतायक्षत्तनो नपातम् ऊतिभिर्जेतारमपराजितम् इन्द्रं देवगं सुवर्विदम् अथिभिर्मधुमध्यमैः अराजगंसेन तेजसा वेत्वाज्यस्य होतर्यजा होतागच्छतिडाभिरिन्द्रमीडितम् आजुह्वानममर्द्यम् देवो देवैः सवैर्यः वज्रहस्तपुरन्दरः। ॐ कल्याणकान्तायै నమో నమః. అద్భుతమైనటువంటి స్ఫురద్రూపంతో శ్రేష్టమైనటువంటి తన యొక్క స్థానం నుంచి అమ్మవారు అదిగో నిత్య కళ్యాణ విశేషాన్ని నిర్వహించుకుంటున్న అందమైనటువంటి క్షణాలు. జయవరవర్ణిని జయవరవర్ణిని వైష్ణవి భార్గవి మంత్రస్వరూపిణి మంత్రమయే సురగణ పూజిత శీఘ్ర ఫలప్రద జ్ఞాన వికాసిని శాస్త్రనుతే భవభయహారిణి పాప విమోచని సాధుజనాశ్రిత పాదయుతే జయ జయ హే మధుసూదన కామిని ధైర్యలక్ష్మి సదా పాలయమాం. అమ్మవారు ధైర్యలక్ష్మీ స్వరూపంతో నిరంతరం ప్రతి ప్రాణిలో కూడా తాను ప్రకాశిస్తూ అద్భుతమైనటువంటి ఫలితాలను ఆ ప్రాణి పొందేటట్లుగా చేస్తోంది. కాబట్టి విభిన్నమైనటువంటి స్థితులలో ఉన్నటువంటి ప్రతి వారు కూడా తాము కొన్ని సందర్భాల్లో భయపడినా మళ్ళీ ధైర్యాన్ని తెచ్చుకొని చక్కగా తమ జీవితంలో సుఖ సంతోషాలను చక్కగా పొందగలుగుతూ ఉన్నారు. అటువంటి ఆ అమ్మవారు ధైర్యలక్ష్య రూపంతో అమ్మా శ్రేష్టమైనటువంటి శరీర వర్ణంతో అద్భుతమైనటువంటి మంత్రస్వరూపంగా మంత్రమయిగా ప్రకాశిస్తున్నటువంటి తల్లి సమస్తమైనటువంటి దేవతా గణాల చేత చక్కగా పూజింపబడుతూ శీఘ్రమంగా ఫలితాన్నిచ్చేటువంటి జ్ఞాన వికాసినిగా శాస్త్రాల చేత పొగడబడుతున్నటువంటి తల్లి స్వామివారి యొక్క సంకల్పానుసారం అదిగో చక్కగా మాంగళ్య రూపంలో స్వామివారి పాదాల దగ్గర అద్భుతమైనటువంటి ఆ పూర్ణఫలం అనేటువంటి కొబ్బరికాయ మీద చక్కగా ఉంచబడిన రూపు ఏదైతే ఉన్నదో స్వరూపం ఆ మాంగళ్య రూపంలో ప్రకాశిస్తూ అమ్మవారు అనుగ్రహదాయినిగా సమస్త ప్రాణులను ఆశీర్వదించారు. స్వామి అదిగో మాంగళ్య ధారణ చేస్తూ ఉన్నారు. సంభోదం భోదం చిత్రకేత ప్రభానాభాన్ సంభాని జ్యోతిష్మాగస్తేజస్వానాదభగ్రస్తబన్నభితబన్నే రోచనో రోచమాన శోభన శోభమాన కళ్యాణ.